पीताम्बरः पेतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य दृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं शिरीष पुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविदिग्यः कौतूहली कोमलवाग्विलासी रजोदिको मध्यमरूपदृक्स्या दाताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुत श्रीमन्मागधर्मा समुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्तः स्वर्णनाभसमन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णु प्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुगुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृध्यतां याति बुधपीडा न जायते। ॐ पीताम्बरः पेतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य दृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधं शिरीष पुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविदिग्यः कौतूहली कोमलवाग्विलासी रजोदिको मध्यमरूपदृक्स्या दाताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुत श्रीमन्मागधर्मा समुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्तः स्वर्णनाभसमन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णु प्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुगुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृध्यतां याति बुधपीडा न जायते। ॐ पीताम्बरः पेतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य दृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम्
उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधम् शिरीष पुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविदिज्ञः कौतूहली कोमलवाग्विलासी रजोदिको मध्यमरूपदृक्स्या दाताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुत श्रीमन्मागधर्मा समुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्तः स्वर्णनाभसमन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णु प्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुगुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृध्यतां याति बुधपीडा न जायते। ॐ पीताम्बरः पेतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य दृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधम् शिरीष पुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविदिज्ञः कौतूहली कोमलवाग्विलासी रजोदिको मध्यमरूपदृक्स्या दाताम्रनेत्रो द्विजराजपुत्रः अहो चन्द्रासुत श्रीमन्मागधर्मा समुद्भवः अत्रिगोत्रश्चतुर्बाहुः खड्गखेटकधारकः गदाधरो नृसिंहस्तः स्वर्णनाभसमन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णु प्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुगुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृध्यतां याति बुधपीडा न जायते। ॐ पीताम्बरः पेतवपुः किरीटी चतुर्भुजो देवदुःखापहर्ता धर्मस्य दृक्सोमसुतः सदा मे सिंहाधिरूढो वरदो बुधश्च प्रियङ्गुकनकश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं नमामि शशिनन्दनं सोमसूनुर्बुधश्चैव सौम्यः सौम्यगुणान्वितः सदा शान्तः सदा क्षेमो नमामि शशिनन्दनम् उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधम् शिरीष पुष्पसङ्काशं कपिलीशो युवा पुनः सोमपुत्रो बुधश्चैव सदा शान्तिं प्रयच्छतु श्यामः शिरालश्च कलाविदिज्ञः कौतूहली कोमलवाग्विलासी रजोदिको मध्यमरूपदृक्स्या दाताम्रनेत्रो द्विजराजपुत्रः
अहो चन्द्रासुत श्रीमन्माघधर्मा समुद्भवः अत्रिगोत्रश्चतुर्बाहु खड्गखेटकधारकः गदाधरो नृसिंहस्तः स्वर्णनाभसमन्वितः केतकी द्रुमपत्राभः इन्द्रविष्णु प्रपूजितः ज्ञेयो बुधः पण्डितश्च रोहिणेयश्च सोमजः कुमारो राजपुत्रश्च शैशवे शशिनन्दनः गुरुगुपुत्रश्च तारेयो विबुधो बोधनस्तथा सौम्यः सौम्यगुणोपेतो रत्नदानफलप्रदः एतानि बुधनामानि प्रातः काले पठेन्नरः बुद्धिर्विवृध्यतां याति बुधपीडा न जायते।